ॐ मनो ज्योतिर्जुखतामा यस्य बृहस्पतिर्जयमिमन्तनो त्वरिष्ठं जयगुं समिमन्तधातु विश्वे देवास इह मादयन्ताम् ॐ प्रतिष्ठा ॐ हृदयाय नमः ॐ अबोधग्निः समिधा जनानां प्रतिधेनुमिवायति मुखासम्मा जह्वा इव प्रवया मुज्जिहानाः प्रवानवः सिस्रतेन कमच्छ शीर्षे स्वाहा ॐ मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृत आजातमग्निं मा कविगुं सम्राज्यमतिथिं जनानामासन्नापात्रं जनयन्त देवाः शिखायैव षट् ॐ मर्माणि ते वर्मणा चादयामि सोमस्त्वा राजामृतेनानुवस्ताम्मा उरोर्वरीयो वरुणस्ते कृणोतु जयन्तं त्वानुदेवा मदन्तु कवचाय ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पात सम्बाहुभ्यां धमति सम्पदत्रैर्द्याव भूमि जनयन् देव एकः नेत्रत्रयाय वौषट् ॐ मानस्तोके तनये मान आयुखिमानो गोकुमानो अस्वे कुरीरिखः मानो वीरानुरभामिनो बधिर्रेहविगमन्तः सदमित्वा हवामहे अस्त्राय फट ध्याये नित्यं महेशं रजतगिरिनिभां चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याकृतिं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं नमः पार्वतीपतये हर हर महादेव। हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधमा गायत्री त्रिष्टुप् पङ्क्त्या सह बृहत्तृष्णिहा ककुप्सूचिभिः सम्यन्तु त्वा द्विपदा चतुपदा त्रिपदा खट्पदाः विछन्दा सच्छन्दाः सूचिभिः सम्यन्तु त्वा सहस्तोमाः सह छन्दस आवृतः सह प्रमारिकयः सप्तदैव्याः पूर्वेकां पन्थामनुदिश्य धीरा अन्वालेभिरेरथ्यो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तथैवैति दूरङ्गमं ज्योतिखां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपशो मणिखिनो तुझे कृणवन्ति विदधे कुधीराः जदपूर्वं जक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविकृत्परिगृहीतममृतेन सर्वं येन यस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजर्युगे यस्मिन् प्रतिष्ठिता रथना भाविवाराः
तस्मिंश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वानिव जन्मनुख्याने नीयतेभिः सुभिर्वाचिन इव हृत्प्रतिष्ठं जदजिरं जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ॐ मा सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपातः भूमिगुं सर्वत्र स्मृतवात्यधिष्ठद्दशाङ्गुलं मा पुरुष एवेदगुं सर्वं जदभूतं जच्च भाव्यं मा उतामृतत्वस्येषानो जदन्येनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोश्च विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयत् पुरुषः पादोश्चेह भवत्पुनः ततो विघ्नं विक्रामशासनानशने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिचत पश्चात् भूमिमतो पुरः तस्माद् सर्वभूतः सम्मृगं मृगदाज्यं पशुस्तासगरे वायव्यानारण्या ग्राम्याश्च ये तस्माद्या सर्वभूतरिचः सामानि जजिरे छन्दांसि जजिरे तस्मादजायत तस्मादस्वा अजायन्त जे केचो भयादतः गावो अजजिरे तस्माज्जाता अजावयः तञ्जयं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिखयसजे जत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमोरुपादा उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य जदवैश्यः पदव्यां शूद्रो अजायत चन्द्रमा मनसो जात चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शेष्णोद्यौः समवर्तत पदव्यां भूर्दिशः श्रोत्र तथा लोकान् अकल्पयन् चत्पुरुषेण हविखा देवाज्यमतन्वत वसन्तोऽस्यासीदाज्यङ्ग्रीक्महिद्मः सर्दविः सप्तास्यासन् परिधयश्रीः सप्तसमिधाः कृताः देवाजद्यन्तन्वाना अवदनन् पुरुषं पशुं मा जज्येन जज्यमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संवृतः पृथिव्यैरसा च विश्वकर्मणः समवर्तताग्रे तस्य तुष्टाभिदधद्रूपमेति तन्मत्स्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विद्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधाभिजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्त्रिभुवनानि विश्वाजो देवेभ्य आतपतिजो देवानां पुरोहितः पूर्वोजो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मं जनयन्तो देवा अग्रे तद्ब्रुवन्नाजस्त्वैवं ब्राह्मणो विद्यातस्य देवा असन्वसे श्रीश्च ते लक्ष्मीश्च पुण्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमस्ति नव्यात्तं इष्णान्निखाण मुम्बैखाण सर्वलोकं मयिखाण।
हरिः ॐ आसुः शिशानो वृषभो न भीमो घना घनः चोभनश्चर्घनीनां संक्रन्दनो निमिष एकवीरः शतगुंसेना अजयशाकमिन्द्रः संक्रन्दनेन निमिषेण विष्णुना चित्कारेण दुष्यवनेन विष्णुना तदिन्द्रेण जयत तत्सहध्वं जुधो नर इकुहस्तेन विष्णुना स इकुहस्तैः सनिघङ्गिभिर्वसि सगुंसष्टा सयुध इन्द्रो गणेन सगुंसृष्टजिसोमपाबाहु सद्विरधन्वा प्रतिहिताभिरस्ता बृहस्पते परिधीया रथेन रक्षोहा मित्राम् अपबाधमानः प्रभञ्जन् सेनाः प्रमिणो जुधा जयन्नस्माकमेद्य वितारथानां बलवीर्याय स्थविरः प्रवीरः सस्वान्वाजी सहमान उग्रः अभिवीरो अभिसत्वासहो जैत्रमिन्द्ररथमातिष्ठ गोवित गोत्रविदं गोविदं वज्रबाहुञ्जयन्तमज्मप्रमृणन्तमोजसा इमगुंसजाता अनुवीरयध्वमिन्द्रगुंसखायो अनुसगुंरवध्वम् अभिगोत्राणि सहसा गाहमानो दयो वीरः शतमन्युरिन्द्रः दुश्यवनः पृतनाकाडयुध्योऽस्माकगुंसेना अवतु प्रयुत्सु इन्द्र आसान्नेता बृहस्पति दक्षिणा जज्ञः पुर एतु सोमः देवसेनानामभिभञ्जति नाञ्जयन्ति नामरुतो जन्त्वग्रह्मा इन्द्रस्य विष्णो वरुणस्य राज्य आदित्यानां मरुतागुंसर्ध उग्रह्मा महामनसां भुवनच्यवानां गोखो देवानां जयतामुदस्तात उदरिखयमघवन्नायुधानुसत्त्वनां मामकानां मनागुंसि उद्वित्रहन् वाजिनानुद्रथानां जयतां जन्तु घोखाः अस्माकमिन्द्रः समृते कुध्वजे कुस्माकं जायिकवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्तु स्मा उदेव अवताहवेखु अमेकाञ्चितं प्रतिलोभयन्ति गृहाणाङ्गानप्वे परेहि अभिप्रेहि निर्दहर्षुशोकैरन्देन मित्रास्तमसा सचन्ताम् अवसृष्टा परापत सर्वे ब्रह्मसगुंसिते गच्छा मित्रान् प्रपद्यस्व मामेकाङ्कञ्चनोचिखः प्रेता जयता नर इन्द्रो वः सर्मजुच्छतु उग्रा वः सन्तु बाहवो नाधिक्या यथा सथ असौ जासेना मरुतः परेखामुद्यैति न ओजसास्पदमाना ताङ्गूहत तमसा पभृतेन जधामि अन्यो अन्यन्न जानन्न यत्र बाणाः सम्पतन्ति कुमाराभिषिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्मजुच्छतु विश्वाहा शर्मजुच्छतु मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजा मृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तं त्वानुदेव मदन्तु हरिः ॐ बिभ्राट् बृहत्पिबतु सौम्यं मध्वायुर्दधद्यपतावविहृतं वातजूतो जो अविरक्षतित्मना प्रजाः पुपोख पुरुधा विराजति उद्यञ्जात वेदसन्देवं वहन्ति केतवः दृशे विश्वाय सूर्यं जेनापावकचक्षसा पुरन्यन्तं जना अनु त्वं वरुण पश्यसि दैव्यावद्वर्जो आगतगुं रथेन सूर्यत्वचा मध्वाजयगुं समञ्जाते तं प्रत्नधायं वेनश्चित्रं देवानां तं प्रत्नधा पूर्वधा विश्वते मथा ज्येष्ठता तिम्बरैकदगुं स्वर्विदं प्रतीचीनं वृजनन्दो हसे धुनिमासुञ्जयन्तमनुया सुवर्धसे अयं वेनश्चोदयत्कृष्णिगर्वा ज्योतिर्जरायुर्रजसो विमाने इममपागुं सङ्गमे सूर्यस्य शिशुन्
सुन्न विपरामतिभिरिहन्ति चित्रं देवानामुदगाधनिकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तुखश्च आनैडाभिर्विदते सुषस्ति विश्वानरः सविता देव एतु अपि यथा जुवानो मत्स्यथानो विश्वं जगदपि पृथिवे मणिका जगच्च विद्रहन्नुदगा अभिसूर्य सर्वन्तरिन्द्रते वसि तारणिर्विश्वदर्शतो ज्योतिकृतसि सूर्य विश्वमाभासिरोचनं मातः सूर्यस्य देवत्वं तन्महित्वं मध्याकर्तोर्विततगुं संजभार जदेदयुक्तः हरितः सदस्तादात्रात्रिवासस्तनुते श्रीमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुते द्यौरूपस्ते अनन्तमन्यदृसदस्य पाजः कृष्णमन्यधरितः सम्भरन्ति असि सूर्यवरादित्यमः असि महस्ते सतो महिमापनस्य तेधा देवमः असि सूर्यस्रवसा महा असि सत्रा देवमः असि मन्ना देवानां सूर्यः पुरोहितो विभुज्योतिरदाभ्यम् आश्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्षता वसूनि जाते जनमान ओजसा प्रतिभागन्नदीधिमा अधिया देवा उदिता सूर्यस्य निरगुंहसः पिप्रीता निरवध्यात तन्नो मित्रो वरुणो मा महन्तामदितिः सिन्धुः पृथिवी उदद्यौः आकृष्णेन रजसा व्रतमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सविता रथेन देवो जाति भुवनानि पश्यन् हरिः ॐ भूर्भुवः स्वः नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुत ते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकसीः जामि गुङ्गिरिसन्तस्ते दिवर्गस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसीः पुरुखं जगता शिवेन वचसा त्वां गिरिसा च वदामसि जतानः सर्वमिज्जगदक्ष्मगुं सुमना असत अद्यवोच्चदधिवक्ता प्रथमो दैव्योऽभिखक अहिश्च सर्वाञ्जं भयः सर्वाश्च जातु धान्यो दराचिः परासुव असौ जसाम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षु श्रिताः सहस्रशो वैखा गुंहेड इमहे असौ जो वसर्पति नीलग्रीवो विलोहितः उतैनङ्गोपा अधिस्रन्नुदहार्जः सदृष्टो मीडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुके अथो जे अस्य सत्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुभयोर्राज्ञोर्ज्याम्माब्जाश्च ते हस्त इखवः पराता भगवो वव वियन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेसन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते तिर्मे दुष्टमहते बभूवते धनुः तयास्मान् विश्वतस्तमयक्ष्मया परिभुजा परिते धन्वनो हेतिरस्मान् विणतु विश्वतः अथो जयखुदिस्तवारे अस्मन्निधेहितं मा अवतत्य धनुष्वगुं सहस्राक्षसते खुदे निषीर्ज सल्याना मुखा शिवो नः सुमना भवन् नमस्त आयुधाय नातताय विष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अभकं मान उच्चन्तमुतमान उच्चितं मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखा मानस्तो वेतनये मान आयुखि मानो
गोकुमानो अस्वे कुरीरिखः मानो वीरान् रुद्रभामिनो वधिर्देहविगमन्तः सदवित्वा हवामहे नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सक्विञ्जराय द्विखीमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बभ्रुषाय व्याधिने नानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय ततायिने चैत्राणां पतये नमो नमः सूताय हन्त्यै वनानां पतये नमो नमो रोहिताय सपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्किताय खदीनां पतये नमो नमो मन्त्रिणे वाणिज्याय कक्षाणां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृष्णाय तया धावते सत्त्वानां पतये नमो नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमो निकङ्गिणे त्वगुभायस्तेनानां पतये नमो नमो निचेरवे परिचराय रण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निकङ्गिन इकुदिमते तस्कराणां पतये नमो नमः श्रीकायभ्यो जिघागुंसभ्यो मुष्णतां पतये नमो नमो शिवभ्यो नक्तञ्चरभ्यो विकृन्तानां पतये नमः नमः उष्णे गिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इकुमध्यो धन्वाय वृषवो नमो नमः आतन्वानेभ्यः प्रतिदधाने वृषवो नमो नमः आयच्छद्भ्यो सद्वृषवो नमो नमो विसृजद्भ्यो विद्यद्वृषवो नमो नमः स्वपद्भ्यो जागृद्वृषवो नमो नमः शयानेभ्यः आसीने वृषवो नमो नमस्तिष्ठद्भ्यो धावद्वृषवो नमो नमः सभाभ्यः सभापतिवृषवो नमो नमो स्वेभ्यो स्वपतिवृषवो नमो नमः आव्याधिनेभ्यो विविधयन्तिवृषवो नमो नमः उग्नादृष्टिगुंहतिवृषवो नमो नमो गणेभ्यो गणपतिवृषवो नमो नमो भ्रातेभ्यो भ्रातपतिवृषवो नमो नमो गृत्सेभ्यो गृत्सपतिवृषवो नमो नमो विरूपेभ्यो विश्वरूपे वृषवो नमो नमः सेनाभ्यः सेनानि वृषवो नमो नमो रथयो अरथे वृषवो नमो नमः क्षत्रिभ्यः संगृहेतृवृषवो नमो नमो महद्भ्यो अर्भके वृषवो नमः नमस्तक्षभ्यो रथकारे वृषवो नमो नमः कुलालेभ्यः कर्मारे वृषवो नमो नमो निखादेभ्यः पुञ्जिष्ठे वृषवो नमो नमः स्वनिभ्यो मृगयो वृषवो नमो नमः स्वभ्यः स्वपति वृषवो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च सितिकण्ठाय च नमः कपदिने च विप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मेढुष्टमाय च कुमते च नमो हृष्वाय च वामनाय च नमो ब्रियते च वरिखीयसे च नमो वृद्धाय च सवृधे च नमो ग्र्याय च प्रथमाय च नमः आसवे च जिराय च नमः शीघ्राय च शीभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगर्भाय च नमो जघन्याय च बुध्न्याय च नमः सोभ्याय च प्रतिसर्याय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नमः उर्वर्याय च खल्याय च नमो वन्य
अन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः सुखेनाय च सुरथाय च नमः सूराय चावभेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिणे च वरुथिने च नमः श्रुताय च श्रुतसेनाय च नमो धुन्धुर्याय च हनन्याय च नमो विष्णवे च प्रमिषाय च नमो निखङ्गिणे च खुदिमते च नमस्तीक्ष्णे खवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च निप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैसन्ताय च नमः कुप्याय च वक्याय च नमो विद्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ख्याय च वर्ख्याय च नमो वात्याय च रेक्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः संगवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रेवधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो विक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः संभवाय च मयो भवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च पार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीत्याय च कुल्याय च नमः सक्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः किदुंसिलाय च क्षयणाय च नमः कपदिने च पुलस्तये च नमः इहिन्याय च प्रपद्याय च नमो विजयाय च गोष्ठ्याय च नमस्तल्प्याय च गेज्याय च नमो हृदयाय च निवेक्प्याय च नमः काट्याय च गवरेष्ठाय च नमः सुख्याय च हरित्याय च नमः पागुंसव्याय च रजस्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णसदाय च नमः उद्गुरमाणाय च विघ्नते च नमः आखिदते च प्रखिदते च नमः इकुकृभ्यो धनुकृभ्यो नमो नमो वः किरीकेभ्यो देवानागुरुदेभ्यो नमो विचिन्वत्केभ्यो नमो विचिन्वत्केभ्यो नमः आदिरतेभ्यः द्रापे अंधसस्पदे दरिद्रनीललोहित आसां प्रजानामेकां पशूनां भेर्माङ्रोन्मोचनः किञ्चना ममता इमा रुद्राय तवसे कपदिने च यद्वीराय प्रभरामहे मतिः जता समसद्विपदे चतुर्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मां जाते रुद्रशिवा तनुः शिवा विश्वाहा भेखजी शिवा रुद्रस्य भेखजी तया नो मिडजीवसे परिणो रुद्रस्य हेतिर्विणक्तु परित्वे कस्य दुर्मतिरगायो अवस्थिरा मघवद्वस्तनुकमीढ्वस्तोकाय तनयाय मृडमीढुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृतिं वसान आचर पिनाकं बिभ्रदा गहि विकृद्रविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगुंहे तयोन्यस्मन्निव पन्तु ताः सहस्राणि सहस्रशो बाहोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति असंख्याता सहस्राणि जे रुद्रा अधिभूम्यां माते कां सहस्रयोजने वधन्वानि तन्मसि अस्मिन् मात्यर्णवे तरिक्षे भवा अधिते कां सहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः सिद्धिकण्ठादिवगुं रुद्रा उपसिताः ते कां सहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः सिद्धिकण्ठाः सर्वा अधः क्षमाचराः ते कां सहस्रयोजने वधन्वानि तन्मसि जे वृक्षे कुशग्विञ्जरा नीलग्रीवा विलोहिताः ते कां सहस्रयोजने वधन्वानि तन्मसि जे भूतानामधिपतयो विशिखासः कपर्दिनः ते कां सहस्रयोजने वधन्वानि तन्मसि जे पदां पतिरक्षय ऐलभृदा आयुर्जुधाः ते कां सहस्रयोजने वधन्वानि तन्मसि जे तीर्थानि प्रचरन्ति शिखाहस्तानि खङ्गिनः ते कां सहस्रयोजने
जने वधन्वानि तन्मसि जेने कुव्यन्ति पात्रे कुपिबतो जनान्न ते खागुंसहस्रयो जने वधन्वानि तन्मसि जयेतावन्तस्य भूयागुंसस्य दिशो रुद्राभितस्थिरे ते खागुंसहस्रयो जने वधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जे दिवि जे गाम्बरिकमिकवा तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोधीचीर दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो बन्तु तेनो मृडयन्तु ते जन्त्रिग्मो जशनो द्वेष्टितमेघाञ्जं मे दद्मः नमोऽस्तु रुद्रेभ्यो जेऽन्तरिक्षे जे काम्वातैकवा तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोधीचीर दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो बन्तु तेनो मृडयन्तु ते जन्त्रिग्मो जशनो द्वेष्टितमेघाञ्जं मे दद्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जे घामन्नमिकवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशोधीचीर दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो बन्तु तेनो मृडयन्तु ते जन्त्रिग्मो जशनो द्वेष्टितमेघाञ्जं मे दद्मः हरिः ॐ मा वयगुं सोमव्रते तव मनस्तनु कुविव्रतः प्रजावन्तः सचे महि एकते रुद्रभागः सस्वस्राम्बिकया तञ्जुकसुस्वाहैखते रुद्रभाग आकुस्ते पशुः अवरुद्रमधिमहजवदेवन्त्यम्बकं जथानो वस्य संस्कर्द्यथानः श्रेयसंस्कर्द्यथानो व्यवसाय याता भेखजम भेखजङ्गवे स्वाय पुरुखाय भेखजं मा सुखं मेघाय मेघ्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं प्रतिवेदनं मा उर्वारुकमिव बन्धनादितो मुक्षीयमामुतः एतत्ते रुद्रावसन्तेन परो मुजवतोतिः अवततधन्वा पिनाकावसः प्रतिवासा अहिगुंसन्नः शिवोतिः त्रायुखञ्जमदग्नेः कश्यपस्य त्रायुखं मा जदेवे कुत्रायुखं तन्नो अस्तु त्रायुखं मा शिवो नामास्वधितिष्ठे पिता नमस्ते अस्तु माहिगुंसेः निवर्तयाम्यायुखेन्नाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय हरिः ॐ मा उग्रश्च भीमश्च ध्वान्तश्च धुनिश्च सासवाश्चाभियुगवाच विक्षिपः स्वाहा अग्निगुंहृदयेन शनिगुंहृदयाग्रेण पशुपतिं कृष्णहृदयेन भवं जग्ना सर्वं मतस्नाभ्यामीशानं मन्युना महादेवमन्तः परसव्येनो ग्रन्देवं वनिष्ठुना वसिष्ठानुः सिंगिनिकोसा उग्रं लोहितेन मित्रगुंसो वृतेन रुद्रं दौर्वृतेनेन्द्रं प्रक्रीडेन मरुतो बलेन साध्यान् प्रमुदा भवस्य कण्ठगुं रुद्रस्यान्तः पार्श्वं महादेवस्य चक्षर्वस्य वनिष्ठुः पशुपतेः पुरी तथा लोमभ्यः स्वाहा त्वचे स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मागुंसेभ्यः स्वाहा स्नावभ्यः स्वाहा स्तभ्यः स्वाहा मजभ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संजासाय स्वाहा वियासाय स्वाहोद्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा कर्माय स्वाहा निष्कृत्यै स्वाहा प्रायश्चित्यै स्वाहा भेषजाय स्वाहा जमाय स्वाहा तकाय स्वाहा मृतवे स्वाहा ब्रह्मणे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा
आद्या वा पृथिवीभ्यागुं स्वाहा। हरिः ॐ वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे जजेन कल्पन्तां प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चितं च म आदितं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मे जजेन कल्पन्तां ओजश्च मे सहश्च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे गानि च मे स्थीनि च मे परुगुंकि च मे शरीराणि च म आयुश्च मे जरा च मे जजेन कल्पन्तां ज्येष्ठ्यं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे वश्च मे जयमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्गिमा च मे द्राघिमा च मे वृद्धं च मे वृद्धिश्च मे जजेन कल्पन्तां सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे महश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिक्यमानं च मे सूक्तं च मे सुकृतं च मे जजेन कल्पन्तां ऋतं च मे मृतं च मे यक्ष्मं च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सुखाश्च मे सुदिनं च मे जजेन कल्पन्तां जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे माश्च मे संविच्च मे ज्ञात्रं च मे सोश्च मे प्रसोश्च मे क्षीरं च मे लयश्च मे जजेन कल्पन्तां सञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रविणं च मे भद्रं च मे श्रेयश्च मे वसीयश्च मे जशश्च मे जजेन कल्पन्तां उच्च मे सुनृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सग्धिश्च मे सपीतिश्च मे कृतिश्च मे वृष्टिश्च मे चैत्रं च म औद्भिर्यं च मे जजेन कल्पन्तां रयश्च मे रायश्च मे पुष्टं च मे पुष्टि च मे विभु च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे कुयवं च मे चितं च मे नं च मे च मे जजेन कल्पन्तां भितं च मे वेद्यं च मे भूतं च मे भविष्य च मे सुगं च मे सुपद्यं च मर्दितं च मर्दिश्च मे कृतं च मे कृतिश्च मे मतिश्च मे सुमतिश्च मे जजेन कल्पन्तां व्रीहयश्च मे जवाश्च मे माखाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे जजेन कल्पन्तां अस्माश्च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे श्यामं च मे लोहं च मे शीशं च मे त्रपु च मे जजेन कल्पन्तां अग्निश्च म आपश्च मे विरुदश्च म ओघरश्च मे कृष्टपश्याश्च मे कृष्टपश्याश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वितं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे जजेन कल्पन्तां वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च म एवश्च म इतिहा च मे गतिश्च मे जजेन कल्पन्तां अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूका च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे जजेन कल्पन्तां मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे दाता च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जजेन कल्पन्तां पृथिवी च म इन्द्रश्च मे तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे समाश्च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे जजेन कल्पन्तां अगुंसुश्च मे रश्मिश्च मे दाभ्यश्च मे धिपतिश्च म उपागुंसुश्च मे त्रजामश्च म ऐन्द्रवायवश्च मे मैत्रा वरुणश्च म आश्विनश्च मे प्रतिपस्तानश्च मे शुक्रश्च मे मन्थी च मे जजेन कल्पन्तां आग्नेयश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुत्वतीयाश्च मे निष्कैवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे
पात्नीवतश्च मे हारियोजनश्च मे जज्येन कल्पन्ताम्मा शुचश्च मे चमसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे दिखवने च मे पूतभिच्चम आधवनीयश्च मे वेदश्च मे बलिश्च मे बविधश्च मे स्वगाकारश्च मे जज्येन कल्पन्ताम्मा अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे द्यौश्च मे गुलयः सत्वरयोदिशश्च मे जज्येन कल्पन्ताम्मा व्रतञ्च मरितवश्च मे तपश्च मे संवत्सरश्च मे होरात्रे ऊर्वशी बृहदरथन्तरे च मे जज्येन कल्पन्ताम्मा एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पंचविंशतिश्च मे पंचविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे जज्येन कल्पन्ताम्मा चातसरश्च मे शौच मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे खट्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे जज्येन कल्पन्ताम्मा त्रयविश्च मे द्वितीयवाच्च मे द्वितीयोहि च मे पञ्चाविश्च मे त्रिवत्सात् मे तुर्जवाच्च मे तुर्जौहि च मे जज्येन कल्पन्ताम्मा पश्चवाच्च मे पष्टौहि च म उक्साच्च मे वसाच्च मरिकवश्च मे वेहश्च मे नड्वाश्च मे धेनुश्च मे जज्येन कल्पन्ताम्मा वाजाय स्वाहा प्रसवाय स्वाहा पिजाय स्वाहा कृतवे स्वाहा वसवे स्वाहा पतये स्वाहा मुग्धाय स्वाहा मुग्धाय वैनगुंसिनाय स्वाहा विनगुंसिन अन्त्यायनाय स्वाहा अन्त्याय भुवनाय स्वाहा भुवनस्य पतये स्वाहा अधिपतये स्वाहा प्रजापतये स्वाहा इयन्ते रान्मित्राय जनतासि जमन ऊर्जे त्वा विष्टे त्वा प्रजानां त्वाधिपत्याय आयुर्जजेन कल्पतां प्राणो जजेन कल्पतां चक्षुर्जजेन कल्पतां गुंसोत्रं जजेन कल्पतां वाग्जजेन कल्पतां मनो जजेन कल्पतां आत्मा जजेन कल्पतां ब्रह्मा जजेन कल्पतां ज्योतिर्जजेन कल्पतां गुंसुर्जजेन कल्पतां कृष्णं जजेन कल्पतां जज्योजेन कल्पतां तोमस्य जदुचरित सामच्च बृहच्चरदन्तरञ्च स्वदेवा अगन्मामृता अभुम प्रजापते प्रजा अभुम वेट् स्वाहा हरिः ॐ मारीचं वाचं प्रपद्ये मनोजजुः प्रपद्ये सामप्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः जो महि प्राणापानौ जन्मे छिद्रं चक्षुखो हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः कयानश्चित्रा भुवधूते सदा वृधः सखा कया सतिष्ठया वृता कस्त्वा सत्यो मदानामगुंहिष्ठो मत्सदन्तसः दृढाचिदारुजे वसु अभिकुणः सखीनामविता चरित्रीणां सतं भवास्यूतिभिः कया त्वन्न ऊत्याभिप्रमन्दसे बृहन्न कया स्तोतिभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवत्वजमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतां सन्नस्तपतु सूर्यः सन्नः कनिक्रतदेवः पर्जन्यो अभिवर्खतु अहानि सम्भवन्तु नः सगुं रात्रिः प्रतिधीयतां
सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रा वरुणारातहव्या सन्न इन्द्रा पूषणा वाजसा तौषमिन्द्रा सोमा सुविताय संजोः सन्नो देवीरभिष्टय आपो भवन्तु पीतये संजोरभिस्रवन्तु नः स्योना पृथ्विनो भवानिक्षरा निवेशनि यच्छानः सर्वसप्रथाः आपो हिष्ठामयो भुवस्थान ऊर्जे दधातन महेरणाय चक्षसे जो वः शिवतमो रसस्तस्य भाजयते हनः उषतीरिव मातरः तस्मा अरङ्गमामवो यशक्षयाय जिन्वथ आपो जनयथा च नः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते द्रिगुंहमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्तां मा मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे धृते द्रिगुंहमा योक्ते सन्दृशिजीव्या संयोक्ते सन्दृशिजीव्या सम्मा नमस्ते हरसे सोचिखे नमस्ते अस्वचिखे अन्यास्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनवे नमस्ते भगवन्नस्तु जतः स्वः समीहसे ततो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान आप ओषधयः सन्तु दुमित्रियास्तस्मै सन्तु जोष्मान् द्वेष्टिजं च भयं दिग्महां तच्चक्षुर्देव हितं पुरस्तात् शुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमदीनाः स्याम शरदः शतं भूयश्च शरदः शतात् हरिः ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु पयः पृथिव्यां पय ओषधिगुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मयिजं मा विष्णोरराटमसि विष्णोः सप्तेस्तो विष्णोः स्यूरसि विष्णो ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा अग्निदेवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमः बलविकरणाय नमो बलाय नमो बलप्रवर्तनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो शिवो नाम शिष्वधितिष्ठे पिता नमस्ते अस्तु मामाहि गुंसीः निवतयाम्यायुखेन्नाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय विश्वानि देव सवितर्दुरितानि परासु वा जद्भद्रन्तन्न आसु वा द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि सर्वेषां वा एकवेदानागुंरसो यत्साम सर्वेषामेवैनमेतद्वेदानागुंरसेनाभिषिञ्चति ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु
अनेन कृतेन श्रीरुद्राभिषेककर्मणा श्रीभवानी शङ्करमहारुद्रः प्रीयतां न मम। श्रीशाम्ब सदाशिवार्पणमस्तु।